विदिताखिलशास्त्रसुधाजलधे महितोपनिषत्कथितार्थनिधे हृदये कलये विमलं चरणं भवशङ्करदेशिक मे शरणम्। करुणावरुणालय पालय मां भवसागरदुःखविदूनहृदम् रचयाखिलदर्शनतत्त्वविदं भवशङ्करदेशिक मे शरणम्। भवता जनता सुहिता भविता निजबोधविचारणचारुमते कलयेश्वर जीव विवेकविदं भवशङ्करदेशिक मे शरणम्। भव एव भवानिति मे नितरां समजायत चेतसि कौतुकिता मम वारय मोहमहाजलधिं भवशङ्करदेशिक मे शरणम्। सुकृते धिकृते बहुधा भवतो भविता समदर्शनलालसता अतिदीनमिमं परिपालय मां भवशङ्करदेशिक मे शरणम्। जगतीमवितुं कलिता कृतयो विचरन्ति महामहसष्फलतः अहिमांशुरिवात्र विभासि गुरो भवशङ्करदेशिक मे शरणम्। गुरुपुङ्गवपुङ्गवकेतनते समतामयतां नहि कोऽपि सुधीः शरणागतवत्सलतत्त्वनिधे भवशङ्करदेशिक मे शरणम्। विदिता न मया विशदैककला न च किञ्चन काञ्चनमस्ति गुरो द्रुतमेव विधेहि कृपां सहजां भवशङ्करदेशिक मे शरणम्। इति श्रीतोटकाष्टकं परिपूर्णम्।